सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनवगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामस्वम् पुरुषानहम् अश्वपूर्वाम् प्रसमद्याम् अस्मिनाथप्रबोधिनीम् श्रियम् देवीमुपक्वये श्रीर्मा देवीर्जुषताम् ताम् स्वस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहो भक्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिराष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुत्तिभासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमसमर्जम् च सर्वाण्यण्डत मे गृहात् गन्धद्वारान्तरादरिषान् नित्यपट्टाङ्गरीषिणीम् ईश्वरीयम् सर्वभूतानाम् तामिहो भक्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमसीमहे वशूनाम् रूपमन्नस्समयश्रेश्रयताम् यशः गर्दमेन प्रजाभूता मयि सम्भव गर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपसृजन्तस्निग्धानि चिक्लेतवस मे गृहे निज देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आर्द्राम् यत्करणीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मी श्रीसूक्तम् ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनवगामिनीम् यस्याम् हिरण्यम् विन्देयङ्गामस्वम् पुरुषानहम् अश्वपूर्वाम् प्रसमद्याम् अस्मिनाथप्रबोधिनीम् श्रियम् देवीमुपक्वये श्रीर्मा देवीर्जुषताम् ताम् स्वस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहो भक्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मिराष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुत्तिभासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अबोधिमसमर्जम् च सर्वाण्यण्डत मे गृहात् गन्धद्वारान्तरादरिषान् नित्यपट्टाङ्गरीषिणीम् ईश्वरीयम् सर्वभूतानाम् तामिहो भक्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमसीमहे वशूनाम् रूपमन्नस्समयश्रेश्रयताम् यशः
गर्दमेन प्रजाभूता मयि सम्भव गर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तस्निग्धानि चिक्लेतवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वां प्रसमद्याम् अश्विनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवीर्जुषताम् तां स्वस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देव सह कीर्तिश्च मनिना सह प्रादुर्भूत